नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं पञ्चविंशः सर्गः। वालिसंस्कारः। सुग्रीवं चैव तारां च साङ्गदां सह लक्ष्मणः समानशोककाकुत्स्थः सान्त्वयन्निदमब्रवीत्। न शोकपरितापेन श्रेयसा युज्यते मृतः। यदत्रानन्तरं कार्यं तत्समादातुमर्हत। लोकवृत्तमनुष्ठेयं कृतं वो बाष्पमोक्षणं। न कालादुत्तरं किञ्चित् कर्म शक्यमुपासितुं। नियतिः कारणं लोके नियतिः कर्म साधनं। नियतिः सर्वभूतानां नियोगेष्विह कारणं। न कर्ता कस्यचित् कश्चित् नियोगे चापि नेश्वरः। स्वभावे वर्तते लोकः तस्य कालपरायणं। न कालकालमत्येति न कालपरिहीयते। स्वभावं च समासाद्य न कच्चिदतिवर्तते। न कालस्यास्ति बन्धुत्वं न हेतुर्न पराक्रमः। न मित्रज्ञादिसम्बन्धः कारणं नात्मनो वशः। किं तु कालपरिणामः द्रष्टव्यः साधु पश्यता। धर्मश्चार्थश्च कामश्च कालक्रमसमाहिताः। इतः स्वां प्रकृतिं वालीं गतप्राप्तक्रियाफलं। धर्मार्थकामसंयोगैः पवित्रं प्लवगेश्वरः। स्वधर्मस्य च संयोगात् जितस्तेन महात्मना। स्वर्गपरिगृहीतश्च प्राणान् परिरक्षता। एषा वै नियतिः श्रेष्ठा यां गतो हरियूतपः। तदलं परितापेन प्राप्तकालमुपास्यतां। वचनान्ते तु रामस्य लक्ष्मणः परवीरः। अवदत् प्रश्रितं वाक्यं सुग्रीवं कदचेतसं। कुरुत्वमस्य सुग्रीव प्रेतकार्यमनन्तरं। ताराङ्गदाभ्यां सहितः बालिनो दहनं प्रति। समाज्ञापय काष्ठानि शुष्कानि च बहूनि च चन्दनादीनि दिव्यानि वालिसंस्कारकारणात्। समाश्वासय चैनं त्वम् अङ्गदं दीनचेतसं। मा भूर्बालिशबुद्धिस्त्वं त्वदधीनमिदं पुरम्। अङ्गदस्त्वानयेन्माल्यं वस्त्राणि विविधानि च घृतं तैलमतो गन्धान् यच्चात्र समनन्तरं। त्वं तारशीबिकां शीघ्रम् आदाय गच्छ सम्भ्रमात्। त्वरा गुणवती युक्ता ह्यस्मिन् काले विशेषतः। सज्जीभवन्तु प्लवगाः शिबिकावहनोचिताः। समर्था बलिनश्चैव निर्हरिष्यन्ति वालिनम्। एवमुक्त्वा तु सुग्रीवं सुमित्रानन्दवर्धनः तस्थौ भ्रातृसमीपस्थः लक्ष्मणः परवीरः। लक्ष्मणस्य वचः श्रुत्वा तारसम्भ्रान्तमानसः प्रविवेश गुहां शीघ्रं शिबिकासक्तमानसः। आदाय शिबिकां तारः स तु पर्यापतत् पुनः। वानरैर्मुह्यमानां तां शूरैर्उद्वहनोचितैः। दिव्यां भद्रासनयुतां शिबिकां स्यन्दनोपमां। पक्षिकर्मभिराचित्रां द्रुमकर्मविभूषिताम् आचिदां चित्रपत्तिभिः सुनिविष्टां समन्ततः। विमानमिव सिद्धानां जालवातायनान्वितां सुनियुक्तां विशालां च सुकृतां विश्वकर्मणा। दारुपर्वतकोपेतां चारुकर्म परिष्कृतां वराभरणहारैश्च चित्रमाल्यौभशोभितां। गुहागहनसञ्चन्नां रक्तचन्दनरूषितां पुष्पौघैः समभिच्छन्नां पद्ममालाभिर्येव च तरुणादित्यवर्णाभिः भ्राजमानाभिरावृताम्। ईदृशीं शिबिकां दृष्ट्वा रामो लक्ष्मणमब्रवीत्। क्षिप्रं विनीयतां वाली प्रेतकार्यं विधीयतां।
ततो वालिनमुद्यम्य सुग्रीवशिबिकां तथा आरोपयद विक्रोशन् अङ्गदेन सहैव तु आरोप्य शिबिकां चैव वालिनं गदजीवितम् अलङ्कारैश्च विविधैः माल्यैर्वस्त्रैश्च भूषितम् आज्ञापयत्तथा राजा सुग्रीवप्लवगेश्वरः और्ध्वदेहिकमार्यस्य क्रियतामनुरूपतः विश्राणयन्तो रत्नानि विविधानि बहून्यपि अग्रदप्लवगायान्तु शिबिकासमनन्तरं राज्ञामृद्धिविशेषा हि दृश्यन्ते भुवि यादृशाः तादृशैरिह कुर्वन्तु वानरा भर्दृसत्क्रियाम् अङ्गदं परिगृह्याशु तारप्रभृदयस्तथा क्रोशन्दप्रययुः सर्वे वानरा हतबान्धवाः ततः प्रणिहिता सर्वाः वानर्योऽस्य वशानुगाः चुक्रुषुर्वीरवीरेति भूय क्रोशन्ति ता स्त्रियः ताराप्रभृदयः सर्वाः वानर्यो हतयूतपाः अनुजग्मुर्हि भर्तारं क्रोशन्त्यः करुणस्वनाः तासां रुदितशब्देन वानरीणां वनान्तरे वनानि गिरयः सर्वे विक्रोशन्तीव सर्वतः पुलिने गिरिनद्यास्तु विविक्ते जलसंवृते चितां चक्रुस्सु बहवो वानराशोककर्षिताः अवरोप्य तदस्कन्धाद् शिबिकां वहनोचिताः तस्तुरेकान्तमाश्रित्य सर्वे शोकसमन्विताः ततस्तारापदिं दृष्ट्वा शिबिकातलशायिनम् आरोप्याङ्गे शिरस्तस्य विललापसुदुःखिता हा वानरमहाराज हा नाथ मम वत्सल हा महार्घमहाबाहो हा मम प्रिय पश्य मां जनं न पश्यसि मम त्वं कस्माच्चोगाभिपीडितं प्रकृष्टमिव ते वक्त्रं गदासोरपि मानदम् अस्तार्कसमवर्णं च लक्ष्यते जीवतो यथा एष त्वां रामरूपेण कालः कर्षति वानरं येन स्म विधवा सर्वाः कृता एकेषु नारणे इमास्तास्तव राजेन्द्र वानर्योप्लवगास्तव पादैर्विकृष्टमध्वानम् आगदा किं न बुध्यसे तवेष्टा ननु नामयिता भार्या चन्द्रनिबाननाः इदानीं नेक्षसे कस्मात् सुग्रीवं प्लवगेश्वर एते हि सचिवा राजन् स्तारप्रभृदयस्तव पुरवासी जनश्चायं परिवार्यासते नग विसर्जयैतान् प्लवगान् यथोचितमरिन्दम तदक्रीडामहे सर्वाः वनेषु मदनोत्कटाः एवं विलपतीं तारां पतिशोकपरिप्लुताम् उत्थापयन्ति स्म तदा वानर्यशोककर्षिताः सुग्रीवेण ततः सार्धम् अङ्गतपितरं रुदन् चितामारोपयामास शोकेनाभिहतेन्द्रियः तदोऽग्निं विधिवद्दत्वा सोपसव्यं चकारः पितरं दीर्घमध्वानं प्रस्थितं व्याकुलेन्द्रियः संस्कृत्य वालिनं ते तु विधिपूर्वं प्लवङ्गमाः आजग्मुरुदकं कर्तुं नदीं शीतजलां शिवां ततस्ते सहितास्तत्र ह्यङ्गदं स्थाप्य चाग्रदः सुग्रीवतारासहिताः शिशिचुर्वालिने जलं सुग्रीवेनैव दीनेन दीनो भूत्वा महाबलः समानशोककाकुस्तः प्रेतकार्याण्यकारयन् ततस्तु तं वालिनमग्र्यपौरुषं प्रकाशमिक्ष्वाकुवरेषुणा हतं प्रदीप्य दीप्ताग्निसमौजसं तथा सलक्ष्मणं राममुपेयिवान् हरिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे वालिसंस्कारो नाम 15 सर्गः।
श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।